श्री गुरुभ्यो नमः हरिः ओम् सहस्रशीर्षेते षोडशर्चस्य सूक्तस्य नारायण ऋषिः पुरुषो देवता अनुष्टुप् छन्दः अन्त्यात्तृष्टुप् पुरुषसूक्तपठने विनियोगः हरिः ओम् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उताम्रतत्त्वस्येषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वबुदैत्पुरुषः पादोऽस्येहाभवत्पुनः ततो विश्वं व्यक्रामत्साशनानशने अभि तस्माद्विराळजायत विराजो अधिपुरुषः स जातो अत्यरिच्य तपश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्म शरद्धविः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्यारुषायश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् पशून्स्तांश्चक्रे वायव्यानारण्यान् ग्राम्यांश्च ये तस्माद्यज्ञात् सर्वहुतरुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात्यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चो भयादतः गावो ओहजज्ञिरे तस्मात्तस्माज्जाता अजावयाः यत्पुरुषं यदा दुःखतिधाव्यकल्पयन् मुखं किमस्य कौ बाहू का वो रूपादा उच्येते ब्राह्मणो अस्य मुखमासीत् बाहूरा जन्यकृतः ऊरुतदस्य यद्वैश्य पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुःसूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुराजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिश श्रोत्रात्तथा लोकाओ अकल्पयन् सप्तास्या आसन् परिधयस्त्रिः सप्त समिधः कृताः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्या आसन् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्या सन्ति देवाः हरिः ओम्।